प्रातस्पराविनलितावदनारविन्दं बिम्बातरं मृदुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डाट्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशं प्रातर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीलसदन्मुलिबल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेष्णीददानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसुन्दुबोधं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशब्दजसुदर्शनवाञ्छनाढ्यं प्रातस्त्वे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविवां करुणानुवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निगमवां मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगदान्दननी परेति वाग्देवतेति वशसा त्रिपुरेश्वरीति यश्लोकपञ्चमिगिदं ललिताम्बिकायाः सौभाग्यदं तुलितं पठति प्रभाते तस्मै ददाति ललिता हृदिप्रसन्ना विद्यां श्रियं विमल सौख्यमनन्तकीर्तिम्. This shloka was composed by Sri Adi Shankaracharya on Devi Lalita. अंगम हरेः पुलकपोष्ठमाश्रयन्ति बृन्दाङ्गने मुकुलाभरणं दमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मङ्गलदेवतायाः दत्याद्यानुगुणो द्रविणाम्बुधाराम् अस्मिन् कञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मधर्ममपनीय चिदाय दूरं नारायणप्रणयनि नयनाम्बुवाः कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरिमीभिरन्वहं त्रैमीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः. This was the Kanakadara Stotram. Now we will be chanting the Mahalakshmi Ashtakam. नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगजय योग संबोधे महालक्ष्मी नमोस्तुते स्थूलस्थूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मात्र महालक्ष्मी नमोस्तुते श्वेतांबरधरे देवी नाना अलंकारभूषिते जगस्थिते जगन्मात्र महालक्ष्मी नमोस्तुते महालक्ष्मी अष्टकस्तोत्रं य पठेन् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठेन् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मी भवेत् नित्यं प्रसन्ना वरदा शुभा. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयम्. ॐ यो ब्रह्माणं विददाति पूर्वं यो वै वेदाञ्च प्रहिणितोति तस्मै तं हदेवमात्मबुद्धिप्रकाशं मुमुक्षुर्वे शरणमहं प्रपद्ये. ॐ शान्ति शान्ति शान्तिः. गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः. सदाशिवसमारम्भां श्रीशङ्कराचार्यमध्यमां श्रीभारतीतीर्थाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. ॐ ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो नमो गुरुभ्यः. अथ दक्षिणामूर्तिस्तोत्रम्. विश्वं दर्पणदृश्यमाननगतुल्यं जान्तर्गतं पश्यन्नात्मनि माया बहिर्वोद्बुधं यदा निद्रया यसाक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवां करो जगदिदं प्राङ् निर्विकल्पं पुनर्मायाकल्पित देशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भत्यपि महायोगो वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकं सत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्
यत्साक्षात्करणाभवेन पुनरावृत्तिर्भवाम्भवनिधो तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये नानाचिद्रकटोदरस्थितमहाद्वीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकर्णद्वाराभिः स्पन्दते जानामीति तमेव पान्तमनुभात्यै तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण् चलां बुद्धिं च शून्यं विदुः स्त्री बालान्धजडोपमासु विहिति भ्रान्ता वृषं मादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूषुप्तपुमान् प्रागस्वाप्स्मिति प्रबोधसमये प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये बाल्यादिषुपि जागृतादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तावर्वर्तमानमहिमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति यो भजतां मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारिणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना वेदतः स्वप्ने जागृति वा एष पुरुषो माया परिभ्रामितस्तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये भूरम्बासनलो अनलो अम्बरमहर्नाथो हिमांशुः पुमान् इत्याबादिचराचरात्मयुधं यस्तैव मूर्त्यष्टकं नान्यत्किञ्चन विद्यते विमृष्टान्यस्मात् परस्माद् विभो तस्मै श्रीगुरुमूर्तये नमिदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्वीटीकृतमिदं यस्माद्मुष्मिं सवे तेनास्य श्रवणतदत्तमननाध्यानाच्च संकीर्तनात् सर्वात्मा महाविभूतिसहितं स्यात् ईश्वरत्वं सतः सिद्धये तत्पुनरष्टदा परिणितं चैश्वर्यमव्याहतम् वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जन्ममरणदुःखछेददक्षं नमामि जन्ममरणदुःखछेददक्षं नमामि जन्ममरणदुःखछेददक्षं नमामि ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते हरि ओम ओम शांति शांति शांति. This is the Nirvanashtakam of Adi Shankaracharya. Mano buddhaya hankara chittani naham na cha shrotra jikve na jagrana netre na cha vyoma bhumin na tejo na vayu chidananda rupa shivoham shivoham na cha prana sangyo na vai pancha vayur na va sapta dhatur na va pancha koshah na va manipadham na chopasta payu chidananda rupa shivoham shivoham न मे द्वेष रागौ न मे लोभ मोहो मदो नैव मे नैव मात्सर्य भावः न धर्मो न चार्थो न कामो न मोक्षच्चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञाः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं न मृत्युर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यच्चिदानन्दरूपः शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकार रूपो विभुत्वा च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तिर्न मे यच्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं. Now we will be reading Adi Shankaracharya's Tattvabodham. This is called a Prakarana Grantham and it is like a basic primer and introduction to Vedanta and all its concepts. Vasudevendra yogindram natva jnanapradam gurum mumukshunam hitarthaya tattvabodho vidiyate sadhana chatushtayam sampanna adhikarinam moksha sadhana bhutam tattvavega prakaram vakshamah. Sadhana chatushtayam kim nitya anitya vastu vivekah iha mutrat phala bhoga viragah shamadhi shat sampattihi mumukshutvam cheti. Nitya anitya vastu vivekah kah nitya vastuvekam brahma तत् व्यतिरिक्तं सर्वम् अनित्यम् अयमेव नित्य अनित्य वस्तु विवेकः विरागः इह स्वर्गभोगेषु इच्छाराहित्यं शमादि साधन संपत्तिः का शमोदम उपरमस्तितिक्षा श्रद्धा समाधानं चयति शमः मनोनिग्रह दमः चक्षुरादि बाह्येन्द्रिय निग्रह उपरमः स्वधर्म अनुष्ठानमेव तितिक्षा का शीतोष्ण सुखदुःखादि सहिष्णुत्वं श्रद्धा कीदृशी गुरु वेदांत वाक्यादिषु विश्वासः श्रद्धा समाधानं किं चित्तैकाग्रता मुमुक्षुत्वं किं मोक्षो मे ब्रूयात् इति इच्छा एतत् साधन चतुष्टयं तत्त्वविवेकस्य अधिकारिणो भवन्ति. तत्त्वविवेकः कः? आत्मा सत्यं तदन्यत् सर्वं मिथ्येति
आत्मा कः स्थूल सूक्ष्म कारण शरीरात् व्यतिरिक्तः पंचकोशातीतः सन् अवस्थात्रय साक्षी सच्चिदानंद स्वरूपः सन् यस्तिष्ठति स आत्मा। स्थूल शरीरं किं पंचीकृत पंचमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादि भोगायतनं शरीरम् अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्विकारवत् एतत् स्थूल शरीरम्। सूक्ष्म शरीरं किं अपंचीकृत पंचमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादि भोगसाधनं पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच प्राणादयः मनश्चैकं बुद्धिश्चैक एवं सप्तदशकलाभिः स यत्तिष्ठति तत् सूक्ष्म शरीरम्। श्रोत्रं त्वक् चक्षु रसन घ्राणमिति पंच ज्ञानेन्द्रियाणि। श्रोत्रस्य दिग्देवता त्वचो वायुः, चक्षुषः सूर्यः, रसनाय वरुणः, घ्राणस्य अश्विनौ इति ज्ञानेन्द्रियदेवताः। श्रोत्रस्य विषय शब्दग्रहणं, त्वचो विषय स्पर्शग्रहणं, चक्षुषो विषय रूपग्रहणं, रसनाय विषय रसग्रहणं, घ्राणस्य विषय गन्धग्रहणमिति। वाक् पाणिपाद पायु उपस्थानीति पंचकर्मेन्द्रियाणि। वाचो देवता वह्निः, हस्तयोर् इन्द्रः, पादयोर् विष्णुः, पायोर् मृत्युः, उपस्थस्य प्रजापतिः इति कर्मेन्द्रियदेवताः। वाचो विषय भाषणं, पाण्योर्विषय वस्तुग्रहणं, पादयोर्विषय गमनं, पायोर्विषय मलत्यागः, उपस्थस्य विषयः आनन्द इति। कारणशरीरं किम् अनिर्वाच अनाद्य अविद्यारूपं शरीरद्वयस्य कारणमात्रं सत्स्वरूप अज्ञानं निर्विकल्पकरूपं यदस्ति तत् कारणशरीरम्। अवस्थात्रयं किं जागृत स्वप्न सुषुप्त अवस्थाः। जागृत अवस्था का श्रोत्रादि ज्ञानेन्द्रियैः शब्दादि विषयश्च ज्ञायते इति यत् स जागृत अवस्था स्थूल शरीराभिमानी आत्मा विश्व इत्युच्यते। स्वप्नावस्था केचित् जागृत अवस्थायां यद् दृष्टं यत् श्रुतं तज्जनितवासनया निद्रासमये यः प्रपञ्चः प्रतीयते स स्वप्नावस्था स्थूल सूक्ष्म शरीराभिमानी आत्मा तैजस इत्युच्यते। अतः सुषुप्तावस्था का अहं किमपि न जानामि सुखेन मया निद्रानुभूयते इति सुषुप्तावस्था। कारणशरीराभिमानी आत्मा प्राज्ञ इत्युच्यते। पंचकोशाः के अन्नमयः, प्राणमयः, मनोमयः, विज्ञानमयः, आनन्दमयश्चेति। अन्नमयः अन्नरसेनैव भूत्वा अन्नरसेनैव वृद्धिं प्राप्य अन्नरूप पृथिव्यां यद् विलीयते तत् अन्नमयकोशः स्थूलशरीरं। प्राणमयः प्राणाद्याः पंचवायवः वागीन्द्रियपञ्चकं प्राणमयकोशः। मनोमयः मनश्च ज्ञानेन्द्रियं मिलित्वा यो भवति स मनोमयकोशः। विज्ञानमयः बुद्धि ज्ञानेन्द्रियं मिलित्वा यो भवति स विज्ञानमयकोशः। आनन्दमयः एवमेव कारणशरीरभूत विद्यास्तमलिनसत्त्वं प्रियादिवृत्तिसहितं सत् आनन्दमयकोशः। एतत् कोशः पञ्चकं। मदीयं शरीरं मदीयाः प्राणाः मदीयं मनश्च मदीया बुद्धिर्मदीयं ज्ञानमिति स्वेनैव ज्ञायते तद्यदा मदीयत्वेन ज्ञातं कटककुण्डलगृहादिकं सस्माद्दृढं तथा पंचकोशादिकं सस्माद्दृढं मदीयत्वेन ज्ञातमात्मा न भवति। आत्मा तर्हि कः सच्चिदानन्दस्वरूपः। सत् किं कालत्रयेऽपि तिष्ठतीति सत्। चित् किं ज्ञानस्वरूपः। आनन्दः सुखस्वरूपः। एवं सच्चिदानन्दस्वरूपं स्वात्मानं विजानीयात्। अतः चतुर्विंशति तत्त्वोत्पत्ति प्रकारं वक्ष्यामः। ब्रह्माश्रय सत्त्वरजस्तमो गुणात्मिका माया अस्ति। तत् आकाशस्सम्भूतः आकाशात् वायुः वायोस्तेजः तेजस्सापः अभ्यः पृथ्वी। यतेषां पंचतत्त्वानां मध्ये आकाशस्य सात्विकांशात् श्रोत्रेन्द्रियं सम्भूतं, वायोः सात्विकांशात् वागीन्द्रियम्, अग्नेः सात्विकांशात् चक्षुरेन्द्रियं, चरस्य सात्विकां रसनेन्द्रियं, पृथिव्या सात्विकांशात् घ्राणेन्द्रियं सम्भूतम्। एतेषां पंचतत्त्वानां समष्टि सात्विकांशात् मनो बुद्धि अहंकार चित्तः अंतःकरणानि सम्भूतानि। संकल्प विकल्पात्मकं मनः, निश्चयात्मिका बुद्धिः, अहंकर्ता अहंकारः, चिन्तनकर्तृ चित्तं। मनसो देवता चंद्रमाः, बुद्धे ब्रह्मा, अहंकारस्य रुद्रः, चित्तस्य वासुदेवः। एतेषां पंचतत्त्वानां मध्ये आकाशस्य राजसांशात् वागीन्द्रियं सम्भूतं, वायोः राजसांशात् पाणीन्द्रियं, वह्नेः राजसांशात् पादेन्द्रियं, जलस्य राजसांशात् उपस्थेन्द्रियं, पृथिव्या राजसांशात् गुदेन्द्रियं। एतेषां समष्टि राजसांशात् पंचप्राणाः सम्भूताः। एतेषां पंचतत्त्वानां तामसांशात् पंचीकृत पंचतत्त्वानि भवन्ति। पंचीकरणं कथमिति चेत् एतेषां पंचमहाभूतानां तामसांशस्वरूपम् एकमेकं भूतं द्विधा विभज्य एकमेकम् अर्धं पृथक् तूष्णीं व्यवस्थाप्य अपरमर्धं चतुर्धां विभज्य स्वार्धमन्येषु वर्धेषु स्वभागचतुष्टयं संयोजनं कार्यं तदा
पञ्चीकरणं भवति। एतेभ्यः पञ्चीकृतपञ्चमहाभूतेभ्यः स्थूलशरीरं भवति। एवं पिण्डब्रह्माण्डयोः ऐक्यं सम्भूतम्। स्थूलशरीराभिमानी जीवनामकं ब्रह्म प्रतिबिम्बं भवति। स एव जीवः प्रकृत्या स्वस्मात् ईश्वरं भिन्नत्वेन जानाति। अविद्योपाधिः सनात्मा जीव इत्युच्यते, मायोपाधिः सन् ईश्वर इत्युच्यते। एवं उपाधिभेदात् जीवेश्वरभेददृष्टिः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं जन्म मरणादि रूपसंसारो न निवर्तते। तस्मात् कारणात् जीवेश्वरयोः भेद बुद्धिः स्वीकार्या। ननु साहंकारस्य किं जिज्ञस्य जीवस्य निरहंकारस्य सर्वज्ञस्य ईश्वरस्य तत्त्वमस्ति इति महावाक्यात् कथं भेदबुद्धिः सदुभयोः विरुद्धधर्मां क्रान्तत्वात् इति चेन्न। स्थूल सूक्ष्म शरीराभिमानी त्वं पदवाच्यार्थः, उपाधिविनिर्मुक्तं समाधिदशासम्पन्नं शुद्धं चैतन्यं त्वं पदलक्ष्यार्थः। एवं सर्वज्ञत्वादिविशिष्ट ईश्वरः तत्पदवाच्यार्थः, उपाधिशून्यं शुद्धचैतन्यं तत्पदलक्ष्यार्थः। एवं च जीवेश्वरयोः चैतन्यरूपेण भेदे बाधका भावः। एवं च वेदान्तवाक्यैः सद्गुरु उपदेशे ते सर्वेष्वपि भूतेषु येषां ब्रह्मबुद्धिरुत्पन्ना ते जीवन्मुक्ताः इत्यर्थः। ननु जीवन्मुक्तः कः? यथा देहोऽहं पुरुषोऽहं ब्राह्मणोऽहं शूद्रोऽहमस्मीति दृढनिश्चयः तथा नाहं ब्राह्मणः न शूद्रः न पुरुषः किन्तु असङ्गः सच्चिदानन्दस्वरूपः प्रकाशरूपः सर्वान्तर्यामी चित् आकाशरूपोऽस्मीति दृढनिश्चयः रूपो अपरोक्षज्ञानवान् जीवन्मुक्तः। ब्रह्मैवाहम् अस्मि इति अपरोक्षज्ञानेन निखिल कर्म बन्ध विनिर्मुक्तः स्यात्। कर्माणि कतिविधानि सन्ति इति चेत् आगामि सञ्चित प्रारब्धभेदेन त्रिविधानि सन्ति। ज्ञानोत्पत्त्यनन्तरं ज्ञानी देहकृतं पुण्यपापरूपं कर्म यदस्ति तत् आगामि इत्याभिधीयते। सञ्चितं कर्म किम्? अनन्तकोटिजन्मनां बीजभूतं सद्यत् कर्मजातं पूर्वादितं तिष्ठति तत् सञ्चितं ज्ञेयं। प्रारब्धं कर्म किमिति चेत् इदं शरीरम् उत्पाद्य इह लोके एवं सुखदुःखादिप्रदं यत् कर्म तत् प्रारब्धं भोगेन नष्टं भवति। प्रारब्धकर्मणां भोगात् एव क्षय इति। सञ्चितं कर्म ब्रह्मैवाहम् इति निश्चय आत्मज्ञानेन नश्यति। आगामी कर्म अपि ज्ञानेन नश्यति। किञ्च आगामी कर्मणां नलिनीदलगतजलवत् ज्ञानिनां सम्बन्धो नास्ति। किञ्च ये ज्ञानिनं स्तुवन्ति भजन्ति अर्चयन्ति तान् प्रति ज्ञानीकृतम् आगामी पुण्यं गच्छति। ये ज्ञानिनं निन्दन्ति द्विषन्ति दुःखप्रदानं कुर्वन्ति तान् प्रति ज्ञानीकृतं सर्वमागामि क्रियमाणं यद्वाच्यं कर्म पापात्मकं तद्गच्छति। तदा च आत्मवित् संसारं तीर्त्वा ब्रह्मानन्दम् इहेव प्राप्नोति तरति शोकम् आत्मवित् इति श्रुतेः। तनुं त्यजत्वा काश्यां शोकशस्य गृहीत्वा ज्ञानसम्प्राप्तिसमये मुक्तासो विगताशय इति स्मृतेश्च इति तत्त्वबोधप्रकरणं समाप्तम्। Now we will be reading Laghu Vakya Vritti, another small treatise of Sri Adi Shankaracharya on Advaita Vedantam. Natva Sri Ramachandrakyam Tattvam Vedanta Gocharam Kurve Pushpanjalim Tikam Vakya Vritte Vistaram Sthulo Mamsamayo Deha Sukshma Syad Vasanamaya Jnana Karmendri Sardham Di Prano Tacharira Gau Ajnanam Karanam Sakshi Bodhastesham Vibhasakah बोधा बासो बुद्धिगतः कर्ता स्यात् पुण्यपापयोः स एव संसरेत् कर्म वशा लोकद्वये सदा बोधा बासा क्षुद्धबोधं विविच्यात् अतियत्नतः जाग्र स्वप्नयोरेव बोधा भास विडम्बना सुप्तौ तु तल्ये शुद्धबोधो जाड्यं प्रकाशयेत् जागरेऽपि धीयस्तूष्णीं भावः शुद्धेन भास्यते धी व्यापाराश्च तद्भास्या चिदाभासेन संयुताः वह्नितप्तं जलं तापयुक्तं देहस्य तापकं चिद्भाषा दीयस्तदा भाषयुक्तान्यं भाषयेत् तथा रूपादो गुणदोषादि विकल्पा बुद्धिगाः क्रियाः ताः क्रियाविषयैः सार्धं भाषयन्ति चितिर्मता रूपाच्च गुणदोषाभ्यां विविक्ता केवला चितिः सैवानुवर्तते रूपरसादीनां विकल्पने क्षणे क्षणे अन्यथा भूता दी विकल्पाश्चितिर्न तु मुक्तासु सूत्रवत् बुद्धिविकल्पेषु चितिः स्थिता मुक्ताभिरावृतं सूत्रं मुक्तयोर्मध्ये इक्षते तथा वृता विकल्पैश्चित स्पष्टा मध्ये विकल्पयोः नष्टे पूर्विकल्पे तु यावदन्नस्य नोदयः
निर्विकल्पकचैतन्यं स्पष्टं तावद् विभासते। एक-द्वि-त्रि क्षणैनैवं विकल्पस्य निरोधनं क्रमेणाभ्यस्तां यत्नात् ब्रह्मानुभवकाङ्क्षिभिः सविकल्पकजीवोऽयं ब्रह्मस्य निर्विकल्पकम् अहं ब्रह्मेति वाक्येन सो अयमर्थो विधीयते। यथा रज्जुसर्पः रज्जु अतिरिक्तः नास्ति एवं जीवः अपि ब्रह्म व्यतिरिक्तः नास्ति इति एवं वेदान्तमर्यादा इत्यर्थः। सविकल्पकचिद्योऽहं ब्रह्मेकं निर्विकल्पकं स्वतः सिद्धा विकल्पास्ते निरोद्धव्याः प्रयत्नतः। शक्यः सर्वनिरोधश्चेत् समाधिं ज्ञानिनां प्रियः तत्शक्तौ क्षणं लुद्ध्वा श्रद्धेया ब्रह्मतात्मनः। श्रद्धालुर्ब्रह्मतां स्वस्य चिन्तयेत् बुद्धिवृत्तिभिः वाक्यवृत्त्या यथाशक्ति ज्ञात्वा ह्यभ्यसतां सदा। तच्चिन्तनं तत्कथनं तत्परस्परबोधनम् एतत् एकपरत्वं च ब्रह्माभ्यासं विदुर्बुधाः। देहाद्विधिवत् ब्रह्माद्विधि दाढ्ये कृतकृत्यता यदा तदायं मृता मुक्तो असो नात्र संशयः। देहात्मज्ञानवत् ज्ञानं देहात्मज्ञानबाधकम् आत्मन्येव भवेत्यस्य स नेच्छन्नपि मुच्यते। आत्मलाभात् न परं विद्यते इति ब्रह्मवेद् ब्रह्मैव भवति। विद्यते हृदयग्रन्थिश्चिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। अध्यात्मयोगादिगमेन देवं मत्वा धीरो हर्षशोको जहाति इत्यादि श्रुतयः आत्मविदः अनर्थहानिम् आत्मस्वरूपसुखप्राप्तिं च प्रतिपादयन्ति इत्यर्थः। कृत्वा पुष्पाञ्जलिं टीकां भगवच्चरणाब्जयोः पुण्यं मयार्जितं किञ्चित् तद्ब्रह्मणि समर्पितम् इति लघुवाक्यवृत्तिटीकायां पुष्पाञ्जल्याभिधायां वेदान्तप्रकरणं सम्पूर्णम्। ओं तत्सद्ब्रह्मार्पणमस्तु। Come to me all who are weary and find life burdensome, and I will refresh you. Matthew. The Serenity Prayer. God grant me the serenity to accept the things I cannot change, the courage to change the things I can, and the wisdom to know the difference. Lord, you know how busy I must be this day. If I forget you, do not forget me. See, I will not forget you. I have carved you on the palm of my hand. Isaiah. Now we will be reciting the Panchikaranam. This is composed by Srimad Adi Shankaracharya. Om Panchikrita Pancha Mahabhutani Tatkarim cha sarvam viradityuchate eda stula shariratmanah indriyer arthopalagdir jagritam tad ubhyabhimatma vishvah etatrayam akarah. Panchikrita Pancha Mahabhutani Pancha Tanmatrani Tatkarim cha Pancha Pranaha दशेन्द्रियाणि मनो बुद्धिश्चेति सप्तदशकं लिंगं भौतिकं हिरण्यगर्भैत्युच्यते एद सूक्ष्म शरीरात्मनः। कर्णेषु उपसंहृतेषु जागृति संस्काराज प्रत्ययः स विषय स्वप्न इत्युच्यते तदुभयाभिमान्यात्मा तैजसः एतत्त्रयम् ऊकारः। शरीरद्वय कारणम् आत्म अज्ञानं साभासं व्याकृतम् इत्युच्यते एतत् कारण शरीरात्मनः। तच्छ न सन्न सन्नपि सत्सन्नं भिन्नं नाभिन्नं नाभि भिन्ना भिन्नं कुतश्चित् न निरवयवं न सावयवं नोभयं किन्तु केवल ब्रह्मात्मैक्य ज्ञानोपनोद्यं। सर्व प्राकार ज्ञानोपसंहारे बुद्धेः कारणम् आत्मना अवस्थानं सुषुप्तिः तद्भयाभिमान्यात्मा प्राज्ञः एतत्त्रयं मकारः। अकारो उकारे उकारो मकारे मकार ओंकारे ओंकारो अहम् एव। अहमात्मा साक्षी केवल चिन्मात्र स्वरूप न ज्ञानं नापि तत्कार्यं किन्तु नित्य शुद्ध भुक्त मुक्त सत्य स्वभावं परमानन्दद्वयं प्रत्यक् भूतचैतन्यं ब्रह्मेवाहम् अस्मि इत्यभेदानाम् अवस्थानं समाधिः। तत्त्वमसि ब्रह्माहमस्मि प्रज्ञानम् आनन्दं ब्रह्म I am आत्मा ब्रह्म इत्यादि श्रुतिभ्यः इति पञ्चीकरणं भवति। इति श्री शंकराचार्य विरचितं पञ्चीकरणं समाप्तम्। Another short Advaitic composition of Sri Adi Shankaracharya. This is called Drik Drishya Viveka, the distinguishing factor between the seer and the seen. Rupam Drishyam Lochanam Drik, Tad Drishyam Draktu Manasam, Drishyadi Vrittaya Sakshi, Drighevanatu Drishyate, Nilapitas Tula Sukshma, Hrasva Dirgadi Vedataha, Nana Vidhani Rupani, Pashye Lochanam Ekada, Andamandya Patatveshu, Netra Dharmeshu Chekada, Sankalpayen Manaha, Shrotra Tvag Ado, Yojatamidam. कामः संकल्प संदेहो श्रद्धा अश्रद्धे दुतीतरे ह्रीर् धीर् बीर् इत्येवमादीन भासयेत् एकदा चितिः न उदेति न अस्तमेत्येष
न वृद्धिं याति न क्षयं स्वयं विभात्य यथान्यन्यानि भासयेत् साधनं विना चिच्छाया वेशतो बुधौ भानं धीस्तु द्विधा स्थिता एक अहंकृतिरन्या अंतःकरणरूपिणी छाया अहंकारयोर ऐक्यं तप्ताय य पिण्डमन्मथं तत् अहंकार तादात्म्य देहश्चेतनाम् आगात् अहंकारस्य तादात्म्यं चिच्छाया देह साक्षिभिः सहजं कर्मजं भ्रान्तिजन्यं च त्रिविधं क्रमात् इति दृग्दृश्य विवेकः विदिता किल शास्त्रसुधा जलदे महितोपनिषत् कथितार्थनिधे हृदये कलये विमलं चरणं भव शङ्कर देशिक मे शरणं करुणावरुणालय पालय मां भव सागर दुःखविदूनुहृदं रचया किल दर्शन तत्त्वविदं भव शङ्कर देशिक मे शरणं भवता जनता सुखिता भविता निजबोध विचारण चारुमते कलये शरजीवि विवेकविदं भव शङ्कर देशिक मे शरणं भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भव शङ्कर देशिक मे शरणं सुकृतेऽधि कृते बहुधा भवतो भविता समदर्शनलालसता अधिदीनमिमं परिपालय मां भव शङ्कर देशिक मे शरणं जगतीमवितुं कलिताकृतयो विचरन्ति महामहसश्लतः अहिमां शुरिवात्र विभासि गुरो भव शङ्कर देशिक मे शरणं गुरुपुङ्गव पुङ्गवकेतन ते समतामयतां नहि कोऽपि सुधी शरणागतवत्सल तत्त्वनिधे भव शङ्कर देशिक मे शरणं विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो धृतमेव विदेहि कृपां सहजां भव शङ्कर देशिक मे शरणं भव शङ्कर देशिक मे शरणं भव शङ्कर देशिक मे शरणम् विना वेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दूरधस्ते पदाम्बोजयुग्म प्रणमेत्य आगत्य सेवां करोमि सकृत्सेवया नित्यसेवाः फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिनामया दोषान् अशेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे अज्ञानिनामया दोषान् अशेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे अज्ञानिनामया दोषान् अशेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे विष्णु सुनाथ श्रीधर ऋषिकेश धनाम ओम तत्सत् ब्रह्मार्पणमस्तु।